अग्रे बलाय च दूरे बलाय च नमः हन्त्रे च अनीयसे च नमः वृक्षेभ्यो हरिकेशेभ्यो नमः ताराय नमः सद्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवकराय च नमः तिथ्याय च तुल्याय च नमः भार्याय च भार्याय च नमः भ्रतगणाय च भरणाय च नमः आदर्याय च लत्याय च नमः सस्याय च धन्याय च नमः शिवत्याय च प्रभायाय च नमो हिरण्याय च प्रबद्धाय च नमः केशसेनाय च क्षयणाय च नमः कपर्दिने